मुरारिसुरार्चितलिङ्गं निर्मलभाषितशोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं। देवमुनिप्रवरार्चितलिङ्गं कामदहर करुणाकरलिङ्गं रावणदर्पविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं। सर्वसुगन्धसुलेपितलिङ्गं बुद्धिवर्धनकारणलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं। कनकमहाफणिभूषितलिङ्गं दक्षसुयज्ञविनाशनलिङ्गं फणिपटिवेष्टितशोभितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्। कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहारसुशोभितलिङ्गं सञ्चितपापविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं। देवगणार्चितसेवितलिङ्गं भावैर्भक्तिभिरेव च लिङ्गं दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्। अष्टदलोपरिवेष्टितलिङ्गं सर्वसमुद्भवकारणलिङ्गम् अष्टदरिद्रविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्। सुरगुरुसुरवरपूजितलिङ्गं सुरवरपुष्प सदार्चितलिङ्गं परमपदं परमात्मकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं। लिङ्गाष्टकमिदं पुण्यं यः पठेत् प्रिय शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। దండం పెట్టుకొని ఇంక స్కూల్కి బయలుదేరు. ఫోర్త్ క్లాస్ మళ్ళీ ఇప్పుడు స్టార్ట్ అయిపోయాయి కదా ఆఫ్టర్ హాలిడేస్. రోజు ఇలా చదవాలి, ఓకేనా?